श्री शान्तमहर्षिविरचितशरभलिङ्गेश्वर अष्टोत्तरशतनामावळि ॐ शरभलिङ्गेश्वराय नमः ॐ शरस्थाय नमः ॐ शरजन्मने नमः ॐ शरभेश्वराय नमः ॐ शरभरूपाय नमः ॐ शरचापधराय नमः ॐ शूरप्रियाय नमः ॐ शरणागतपालकाय नमः ॐ शरणार्तिहराय नमः ॐ शरीरपराक्रमाय नमः ॐ शतानन्दाय नमः ॐ शाश्वताय नमः ॐ शान्तिदाय नमः ॐ शुभाननाय नमः ॐ शुभङ्कराय नमः ॐ शुद्धज्ञानिने नमः ॐ शुभात्मने नमः ॐ शुद्धात्मने नमः ॐ शून्यात्मने नमः ॐ शून्यभावनाय नमः ॐ शूलिने नमः ॐ श्रुतिगम्याय नमः ॐ शुद्धहृदयाय नमः ॐ शूरसेनाय नमः ॐ सुदक्षाय नमः शर्वाय नमः ॐ शान्तचित्ताय नमः ॐ श्रुतिभिस्तुतवैभवाय नमः ॐ श्रुतिजालप्रबोधाय नमः ॐ शोणक्षोणीधराय नमः ॐ शम्बरारातये नमः ॐ शतायागाय नमः ॐ शतानन्दाय नमः ॐ शमधुराय नमः ॐ शूलपाणये नमः ॐ शान्तप्रियाय नमः ॐ शब्दब्रह्मणे नमः ॐ शमप्राप्त्याय नमः ॐ शर्मदाय नमः ॐ शतक्रतवे नमः ॐ शङ्गाय नमः ॐ शुष्क्याय नमः ॐ शमनक्षमाय नमः ॐ शुभकराय नमः ॐ शुभ्रमूर्तये नमः शुचिस्मिताय नमः ॐ शुद्धस्फटिकसङ्काशाय नमः ॐ श्रुतिप्रस्तुतवैभवाय नमः ॐ शाक्तदर्शनविश्रुताय नमः ॐ शब्दाकर्षणरूपिणे नमः ॐ शर्मणे नमः ॐ शत्रुघ्नाय नमः ॐ शङ्कराय नमः ॐ शशिशीतलाय नमः ॐ शशिशेखराय नमः ॐ शाम्भवाय नमः ॐ शमाय नमः ॐ शत्रुमथनाय नमः शम्भवे नमः ॐ शक्रपूज्याय नमः ॐ शास्त्रे नमः ॐ शापवर्जिताय नमः ॐ शक्तिपूज्याय नमः ॐ शङ्करिप्रियाय नमः ॐ शाश्वतैश्वर्यविभवाय नमः ॐ शरच्चन्द्रनिभाय नमः ॐ शापानुग्रहदाय नमः ॐ शङ्कधरप्रियाय नमः ॐ शत्रुनिषूदनाय नमः ॐ शापानुग्रहकाय नमः ॐ शक्त्रे नमः ॐ शरण्याय नमः ॐ शब्दादिगाय नमः ॐ शनविशारदाय नमः ॐ शरीरयोगिने नमः ॐ शान्तारये नमः ॐ श्रमगताय नमः ॐ शुभाय नमः ॐ शुक्रपूज्याय नमः ॐ शुक्रभोगिने नमः ॐ शुभ्रभक्षणतत्पराय नमः ॐ शरदानायकाय नमः ॐ शस्त्रविद्याविशारदाय नमः ॐ शुद्धबुद्धाय नमः ॐ शत्रुप्रतापनिधनाय नमः ॐ शङ्खपालाय नमः ॐ शुद्धदेहाय नमः ॐ शोकहारिणे नमः ॐ शक्तिहस्ताय नमः ॐ नमः शक्तये नमः ॐ शान्ताय नमः ॐ शक्तिपूजापरायणाय नमः ॐ शशाङ्कमौलये नमः ॐ शान्तात्मने नमः ॐ शक्तिमार्गपरायणाय नमः ॐ शब्दपतये नमः ॐ शरीरत्रयनायकाय नमः इति श्री शान्तमहषिविरचिता शरलिङ्गेश्वर अष्टोत्तरशतनामावली सम्पूर्णम् धन्यवादलु